दुर्वाहा प्राशावावतपोना गच्छद्रेण वावितरेण सूर्यस्य रश्मिभिः ओम पृथिवीति मंत्रस्य वेदपुष्टादिशिः सुतलं छन्दः कूर्मो देवतायासन पवित्रकर्णे विनियोगः भूमिं स्पर्शयेत पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता पञ्चधारयमां देवी पवित्रं कुरु चासनम् हस्ते गन्धाक्षस पुष्पाणि गृहीत्वा ओम प्रणम्य शिरसा देव गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं लभते धनं पुत्राभिलभते पुत्रान् मोक्षाभिलभते गतिं जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नान्तसंशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः गणमूर्तये नमः। स्वस्ति श्रीमन्महागणाधिपतये नमः।